श्रीस्तोत्रं लक्ष्मीनाथसमारम्भं नाभयामनमध्यमम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्परं वसुदेवसुतं देवं कंसचानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् अधश्रीस्तोत्रं पुष्कर उवाच राज्यलक्ष्मी सरत्वाय यद इन्द्रेण पुराश्रयः स्तुतिः कृता तदा राजं जयाद्यं स्तुतिमाचरेत् इन्द्रवाच नमस्ते सर्वलोकानां जननीं मध्यसम्भवां श्रियमुन्निद्ध पद्माक्षं विष्णुवक्षस्थलस्थितां त्वां सिद्धिस्थं स्वदा स्वाहा सुधा त्वं लोकपावनी संध्या रात्रि प्रभामूर्ति मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवीं त्वं विमुक्तफलदायिनीम् अन्वेषके त्रयी वार्ता दण्डनीतिस्थमेव च सौम्य जगद्रूपैः स्वयैतद्धेवी पूरितम् कात्मान्यत्व अमृते देवी सर्वयज्ञं मयं वपु अद्यासे देवदेवस्य योगचिन्त्यं मदावृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टपायमभवत्वदीयाधीनं समेधितं दाराः पित्रस्तदाकारं श्रद्ध्यानधनादिकं भवेत् तन्महाभागे निक्षं तद्वेषणार्णां शरीरारोग्यमैश्वर्यमविपक्षक्षयसुखं देवी तद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं तं माता सर्वलोकानां देवदेवो हरिः पिता पिता त्वयेदविष्णुचाक्ष जगत्व्याप्यं चराचरं मानकोशं तथा क्रोष्टं माङ्गेकं मा परिष्यदम् मा शरीरं करत्रं च त्यजेदाः सर्वपावनी मा पुत्रं मा घरं द्वारां मा पशुं विभूषणं त्यजेद मम देवस्य विष्णुवक्षस्थलालये सच्चेन स्वच्छशौचाभ्यं तथा शीलाद्भिर्गुणैः त्यज्यन्ते नराः सज्जाः सन्त्याक्तये त्वया माले त्वया लोकितसज्जशीलाधैर्याभिलैर्गुणैः कुलैः स्वय्यस्य यज्ञन्ते पुरुषान् गुणापि सश्लाघः सघनीधन्यः सकुलीनः स्नबुद्धिमान् ससूरः स च विक्रान्तः यस्त्वया देवी वीक्षितः सज्जो वैगुण्यामायन्ति शीलाद्य सकलगुणाः परास्मुखे जगद्राज्ञि यस्य त्वं विष्णुवल्लभे न ते वर्णयितुं शक्तात् गुणान् त्रिवहापि वेदसः प्रसीद देवी पद्माक्षी मा स्म साक्षी कदाचन पुष्कर उवाच एवं सुताधौ ददौ श्रीस्य वरमिन्द्रियाय सेप्सितं सुस्थिरत्वं च राज्यस्य सङ्ग्रामविजयादिकं स्वस्तोत्रपाठश्रवणकर्तॄणां भक्तिमुक्तिदं श्रीस्तोत्रं सततं तस्मात् पठेत् च शृणुयात् नरः इत्यग्निपुराणे श्रीस्तोत्रं सम्पूर्णम्।